उपस्थितिपत्रं प्रायः तत्रैव अस्ति, तत्रैव स्यात्। अस्तु, निरुक्तं युष्माकम् अस्ति पुस्तकं, तदस्ति, सम्यक् अस्ति। उमाशङ्करमहोदयस्य खलु, सम्यक् अस्ति। निरुक्तशास्त्रं कैश्चित् पूर्वमधीतमस्ति वा? नेट् समये किञ्चित् अधीतमासीत्, किन्तु संस्थानस्य स्पर्धासु निरुक्तं न स्यात्, अस्ति वा? इदानीमस्ति, शलाकायाम् अस्ति, भाषणे अस्ति। निरुक्तशास्त्रस्य अन्यान्यशास्त्राणां यथा तथा समीचीनमध्ययनं दीर्घकालिकम् अथवा साम्प्रदायिकं पारम्परिकम् अध्ययनं तावत् न दृश्यते अस्मिन् काले। पूर्वकाले तु आसीदेव, अस्मिन् काले तथा न दृश्यते। केचित् आर्यसमाजीयाः, आर्यसमाजपरम्परायां निरुक्तशास्त्रे उत्तमाः पण्डिताः सन्ति, वैदिकसम्प्रदायेपि सन्ति, किञ्चित् विरलाः सन्ति। पारम्परिकम् अध्ययनं नास्ति इति कारणात् तत्र तथा छात्राणामपि प्रवृत्तिः, परिचयः अपि न भवति। शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति अमरकोशे यदुक्तं तदेव सर्वैः आदृतमेव अस्ति। तत्र पाणिनीयशिक्षाशास्त्रे छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते, ज्योतिषामयनं चक्षुः, निरुक्तं श्रोत्रमुच्यते इत्युक्तमस्ति। तत्र वेदपुरुषस्य परिकल्पनायां एकैकम् अङ्गं परिकल्पितमस्ति। पादः छन्दशास्त्रम् इत्युक्तं, यतोहि छन्दः नाम गतिप्रधानं भवति, तस्मात् पादसमानता तत्र सिद्ध्यत्येव। कल्पशास्त्रं नाम विदोक्तं कर्म यथा अनुष्ठातव्यं तथा क्रियापद्धतिं प्रदर्शयति, तत् प्रायोगिकं शास्त्रमस्ति। शास्त्रोक्तस्य कर्मणः प्रयोगं प्रतिपादयति कल्पशास्त्रं, तस्मात् हस्तः इत्युक्तं, हस्तः कार्यप्रधानः भवति। हस्तौ कल्पोऽथ पठ्यते इत्युक्तं। ज्योतिषामयनं चक्षुः, ज्योतिषां शास्त्रं, मार्गः तत् शास्त्रं चक्षुः इत्युक्तमस्ति, यतोहि ज्योतिषशास्त्रं नाम तत् ज्योतिषां शास्त्रं खलु, ज्योतिषां शास्त्रं। चक्षुः अपि ज्योतिःप्रधानं, तस्मात् कारणात् तत् शास्त्रं चक्षुः इत्युक्तं। निरुक्तं श्रोत्रमुच्यते इत्युक्तं, निरुक्तम् इति यत् शास्त्रम् अस्माकम् अस्ति तत् श्रोत्रं, कर्णेन्द्रियं भवति इति। किमर्थं कर्णेन्द्रियम् इति चेत् निरुक्तशास्त्रम् अर्थप्रधानं, लोके अर्थः शब्दं विना न लभ्यते, तस्मात् अर्थग्रहणं नाम शब्दद्वारकमेव तद्भवति। विना शब्दम् अर्थः नैव प्रतीयते, बौद्धिक अर्थोऽपि बौद्धिकशब्देनैव तिष्ठति। बौद्धिकशब्दः यदि नास्ति तर्हि बौद्धिक अर्थोऽपि न भवति। अस्माकं जीवनम् एवं प्रवर्तितमस्ति, शब्दोऽप्यस्त्येव खलु मनसि अपि,
बौद्धार्थः इति अस्माभिरुच्यते बुद्धिस्तार्थः इति तस्यापि बौद्ध शब्दः भवत्येव बुद्धिस्तः यदि शब्दो नास्ति तर्हि शब्दस्य उच्चार एव न संभवति अतः अर्थस्य ग्रहणं नाम शब्दद्वारकं शब्दः कर्णेन्द्रिय साहाय्येनैव ग्रहीतुं शक्यः तस्मात् तत्र वस्तुतः अर्थस्यैव ग्रहणं तात्पर्यतः अस्ति शब्दग्रहणं तत् प्रासंगिकम् निरुक्तशास्त्रम् अर्थप्रधानं व्याकरणशास्त्रं शब्दप्रधानं व्याकरणशास्त्रे अर्थस्य चिन्ता नास्ति इति नाभिप्रायः किन्तु तत्र प्रधानतया शब्दस्वरूपाद्यालोचनमेव दृश्यते शब्दरूपसिद्धिरेव मुख्यतया दृश्यते व्याकरणशास्त्रे किन्तु अत्र शब्दरूपसिद्धिर्नास्ति शब्दस्य अर्थदृष्टिः दृश्यते शब्दस्य अर्थनिरूपणम् इदं शास्त्रम् तस्मात् किमस्ति श्रोत्रं निरुक्तशास्त्रं नाम श्रोत्रम् अर्थग्रहणतात्पर्येण तिष्ठति अर्थग्रहणफलकत्वेन श्रोत्रं तिष्ठति शब्दग्रहणफलकत्वेन नास्ति शब्दग्रहणं तत् प्राथमिकं कार्यं यथा जलम् आनयतु इति अहं कथयामि तदा कश्चित् जनः जलम् आनयति इति आलोचयति भवानेव जलम् आनयति भवान् जलमात्रम् आनयति वा अन्यदपि आनयति वा सत्यं यत् पात्रस्य आनयनमस्ति तत् जलम् इति न गण्यते अस्माभिः जलानयनम् इत्यत्र पात्रानयनमप्यस्ति किन्तु पात्रानयनं तत्र गौणं जलानयनं प्रधानम् एवम् अर्थः पदं विना न लभ्यते इत्यतः अर्थस्य ग्रहणं नाम प्रथमतः पदग्रहणं भवति पात्रं विना एव जलस्य ग्रहणं न भवति पात्रं वा पत्रं वा अञ्जलिर्वा यत्किञ्चित् वस्तु तत्र भवेत् तदा एव जलग्रहणं भवति तस्मात् जलग्रहणस्य पूर्वं कार्यं पात्रग्रहणं तद्वदत्र शब्दग्रहणम् एवं सम्बन्धेन निरुक्तं श्रोत्रमुच्यते इत्युक्तम् निरुक्तम् इति यत् शास्त्रमस्ति तस्य शब्दस्य द्विधा अर्थः उच्यते तत्र व्याख्याकर्तॄणाम् अभिप्रायभेदः दृश्यते कैश्चित् वच परिभाषणे इत्यस्य नि इत्युपसर्गपूर्वकं क्तप्रत्ययः भवति इत्युक्तं कैश्चित् ब्रूञ्व्यक्तायां वाचि इत्यपि उक्तम् उभयतापि क्तप्रत्ययान्तं रूपं समानम् वच परिभाषणे इत्यपि भवितुमर्हति तव मध्ये मध्ये निर्ब्रवीति इत्याद्युक्तिरपि दृश्यते तस्मात् ब्रूञ्व्यक्तायां वाचि इति कैश्चिदपि उक्तम् उभयथापि भवितुमर्हति निर्वचवचनं नाम तत्र शब्दस्वरूपालोचनापेक्षया अर्थदृष्टिर्भवति उदाहरणमहमेकं लौकिकं प्रदर्शयामि महाभारतम् इति ग्रन्थः अस्ति महान्तः भारताः यस्मिन् सन्ति तत् महाभारतम् इत्युक्तम् महान्तः श्रेष्ठाः भारताः भरतकुलोत्पन्नाः नृपतयः यस्मिन् वर्णिताः ते महाभारताः इति उच्यन्ते ते महान्तः भारताः महान्तः भारताः यस्मिन् वर्ण्यन्ते तत् महाभारतम् एवं सामान्यतया वयं वदामः किन्तु निरुक्तदृष्ट्या अस्य भिन्नः अर्थः महत्वात् भारवत्वाच्च महाभारतमुच्यते इति महत्वमस्य अस्ति भारवत्वमस्ति अतः एतत् महाभारतम् अर्थदृष्टिः भिन्ना यथा नेत्रम् इत्युच्यते नेत्रम् इत्यस्य कः अर्थः इति चेत् पदार्थं प्रति अस्मान् नयति इति कारणात् नेत्रम् इति अत्र कः प्रत्ययः कस्मिन् अर्थे किं सूत्रम् इत्यादि प्रश्नः नैव कर्तव्यः अत्र अर्थ इत्थम् इत्युच्यते शीर्यते इति शरीरं
दिह्यते इति देहः शीर्यते नाम क्षीयते दिह्यते नाम वर्धते एवं पदानाम अंतरभिप्राय सेंस सेंस इत्युच्यते शब्दस्य एतत् सेंस अस्ति अत्र इति तत् पदानाम अंतरभिप्रायः साररूपाभिप्रायः अस्ति तं प्रतिपादयति इदं निरुक्तशास्त्रं तस्मात् अत्र द्विधा उच्यते निरुक्तं एतत् युष्माभिः सम्यक् अवगमनार्थम् एतत् मया वक्तुं शक्यं कठोपनिषद्भाष्ये जनरल् असोसियेट् खलु तत् कठोपनिषद्भाष्यं तत्र आरम्भे उपनिषत्शब्दार्थः व्याख्यातः उपनिषत् इति शब्दस्य द्वौ अर्थौ तेन उक्तं मुख्यतया सः शब्दः विद्यायां भवति गौणतया ग्रन्थे भवति इति एवमत्रापि निरुक्तम् इति शब्दं मुख्यतया शास्त्रे भवति अर्थात् विद्यायां ज्ञाने भवति गौणतया तत्प्रतिपादके ग्रन्थे भवति इति निरुक्त इति शब्दस्यापि निरुक्तिः इत्थं दर्श्यते निःशेषेण निष्कृष्टतया उक्तम् उक्तम् वचनम् इति निरुक्तम् इति उच्यते अत्र क्तप्रत्ययः भावे गृहीतः अस्ति वचनम् उक्तम् यथा गमनं गतम् इत्युच्यते तद्वत् वचनम् उक्तं भवति भवितुमर्हति तु भावे कः स्वीक्रियते चेत् भवत्येव निःशेषेण नाम सम्पूर्णतया सामग्र्येण समस्ततया कार्त्स्नेन निष्कृष्टतया नाम सुस्पष्टतया संशयः यथा पुनर्न स्यात् तथा निःशेषेण कथनं तत् निःशेषेण इत्युच्यते शेषः नाम अवशिष्टभागः अवशिष्टभागः किञ्चिदपि यथा न तिष्ठति तथा कथनं निःशेषं हतराक्षसः पुनरगात् तत् अध्यात्मरामायणस्य मङ्गलश्लोके निःशेषं हतराक्षसः निःशेषं शेषं विना राक्षसान् नाशितवान् यः सः निःशेषच्युतचन्दनस्तनतटं तत्रापि अस्ति तस्मात् निर्नित्यस्य सामग्र्यं स्पष्टता इति द्वौ अर्थौ अत्र प्रदत्तौ तथा वचनम् उक्तं कथनम् इति एतस्यैव साधारणतया निरुक्तस्यैव अस्माभिः किम् उच्यते निर्वचनम् इत्यपि उच्यते खलु लोके निर्वचनम् धातुः समानः एव सैव भवति निर्वचनम् इत्येव अस्माकं व्यवहारः अस्ति निर्वचनम् एवं मया दृष्टं निःशेषेण निष्कृष्टतया उच्यते येन तत् निरुक्तम् एवमपि अस्य शब्दस्य निरूपणं दृश्यते येन शास्त्रेण निःशेषेण पदार्थः उच्यते तन्निरुक्तं शास्त्रं भवति इति पदानाम् आलोचना एव बहु क्रियते तत्र महत् फलमपि न लभ्यते सामान्यमेव फलमस्ति एतत् किम् अस्ति लोकोक्तिः अस्ति नासापेक्षया नासा मौक्तिकमेव बृहत् जातम् इति महिलानां कदाचित् अस्मिन् काले एवं दृश्यते
एतत् नासायां यत् एतत् स्थाप्यते खलु रिङ्ग् रिङ्ग् इत्युच्यते नोस् रिङ्ग् इति तदेव बृहत् भवति नासा न दृश्यते निरुक्तशास्त्रम् एवम् आगतमस्ति निरुक्तम् इति शब्दस्य एवम् अभिप्रायः उच्यते इदमेकं वेदाङ्गमस्ति वेदस्य अङ्गं यतोहि वेदशब्दानाम् अर्थम् इदं शास्त्रं निरूपयति तत्र ऋग्वेदभाष्यभूमिकायां सायणाचार्यैः निरुक्तस्य एकं सामान्यं लक्षणम् उच्यते पदार्थावबोधे निरपेक्षतया पदजातं यत्रोक्तं तन्निरुक्तम् इति एतदपि लक्षणं कैचित् स्वीकृतमस्ति पदार्थावबोधे निरपेक्षतया पदजातं यत्रोक्तं तन्निरुक्तम् निरपेक्षतया नाम अन्य अनपेक्षया मन्त्राद्यन अन्यसाधनानपेक्षया पदजातं यत्र अर्थपूर्वकं निरूपितं भवति अर्थशः निरूपितं भवति तन्निरुक्तम् इति सामान्यतः तैः ऋग्वेदभाष्यभूमिकायाम् उक्तं ऋग्वेदभाष्यभूमिकाग्रन्थः बहु सुन्दरः अस्ति पूर्वमत्र पाठ्यत्वेन आसीत् इदानीमस्ति वा नास्ति खलु यतोहि यावत्पर्यन्तमासीत् तावत्पर्यन्तं मया एव पाठितः अस्ति सः ग्रन्थः एवं निरुक्तम् उक्तमस्ति यथा अन्यत् अन्यत् शास्त्रम् अनादिकालात् प्रवृत्तमस्ति तद्वत् इदमपि शास्त्रम् अनादिकालादेव प्रवृत्तम् अस्मिन् काले ग्रन्थोपलब्धिदृष्ट्या यास्ककृतं निरुक्तम् इति ग्रन्थः निरुक्तम् इत्येव अस्य ग्रन्थस्य नाम निरुक्तम् इति ग्रन्थः अस्माकं प्राचीनतमः ग्रन्थः किन्तु एषा विद्या अनादिकालादेव प्रवृत्ता अस्ति यथा पाणिनिः एव व्याकरणशास्त्रस्य प्रथमः वक्ता नास्ति पाणिनेः पूर्वमपि शास्त्रमस्ति एव किन्तु अस्मद् ग्रन्थोपलब्धिदृष्ट्या सः अस्मान् प्रति वक्ता अस्ति अर्थात् पाणिनिद्वारकमिदं शास्त्रम् अस्मिन् काले अस्माकं कृते एवं यास्कद्वारकमिदम् अस्माकं शास्त्रम् अत्र शौनकश्रौतसूत्रं युष्माभिः कल्पशास्त्रमधीयते चेत् ज्ञायते एतत् सर्वं श्रौतप्रक्रियायां भवति शौनकस्य श्रौतसूत्रे यास्कस्य उल्लेखः भवति शौनकः पाणिनितः अपि प्राक्तनः पाणिनेः कालः पञ्चमशतकम् इति उच्यते पञ्चमशतकं पाणिनेः कालः बि सि इ क्रिष्टाब्दपूर्वपञ्चमशतकं पाणिनेः प्रायिकः अयं समयः इत्युच्यते शौनकः पाणिनितः अपि पूर्ववर्ति इति कृत्वा प्रायः पण्डिताः किं कुर्वन्ति एकशतवर्षं पृष्ठतः गच्छन्ति तत् 6 BCE इति कुर्वन्ति एकशतवर्षमेव किमर्थं तत्र किं मानम् इति चेत् न ज्ञायते इदानीं शौनकश्रौतसूत्रे यास्कस्य उल्लेखो भवति इति कारणात् शौनकादपि प्रायः एकशतवर्षं पृष्ठतः अयं तिष्ठेत् इति सम्भावनया केवलम् ऊहमात्रेण अत्र सप्तमशतकं बि सि इ यास्कस्य कालः इति कल्पयन्ति अर्थात् सामान्यतया पाणिनि शौनकाभ्यामपि अयं प्राक्तनः इति सामान्य अभिप्रायः यस्कगोत्रे सञ्जातः इति कारणात् यस्कस्य अपत्यम् इति कारणात् यस्कापत्यम् अयं भवति इति कारणात् यास्कः इत्युक्तं वस्तुतः अस्य नामधेयं किम् इति न ज्ञायते इति उच्यते अपि च यास्कात् प्राक्तनाः अनेके निरुक्तकाराः सन्ति यास्कात् प्राक्तनाः यास्कात् प्राक्तनाः निरुक्तकारा यथा औपमन्यवः
वार्ष्यायणी औदुंबरायण अग्रायण गार्ग्य शाकपूणी एवं अनेके अस्मिन् ग्रंथे उल्लिखिताः सन्ति। इतः परम अस्माकं पाठ्यभागे एव केचन लभ्यन्ते। कौत्सः निरुक्तकारः प्राक्तनः अपि अत्र भवन्ति। अपि च अत्र निरुक्तशास्त्रस्य अन्ते तत्र अन्तभागे दृश्यते व्याख्याने नमः पारस्कराय नमो यास्काय इति। नमः पारस्कराय नमो यास्काय अर्थात् एतद् वाक्यं यास्केन कृतं नास्ति इति पण्डिताः वदन्ति। यतो हि यास्कः आत्मानमेव न प्रणमति खलु। नमो यास्काय इति तस्मात् पारस्करः इति कश्चन सत्यं पारस्करः इति प्राक्तनः कश्चित् आसीत् इति वदन्ति। तत्र वाक्येन तद् प्रतीयते। पारस्कर प्रभृतीनि च संज्ञायाम् इति एकं सूत्रमस्ति खलु। पारस्कर प्रभृतीनि च संज्ञायां पाणिनीयसूत्रमस्ति। तस्य सूत्रस्य भाष्ये परस्करः देशः इत्युक्तं परस्करदेशे जातः पारस्करः इति। तस्यापि नाम किम् इति न ज्ञायते। अयं यास्कादपि पूर्ववर्ती इति पण्डिताः कथयन्ति। एवं प्राचीनाः केचित् निरुक्तकाराः दृश्यन्ते। ततः परं निरुक्तकारः न दृश्यते, व्याख्याकारः दृश्यते। तत्र प्रसिद्धः व्याख्याकारः अस्ति दुर्गः, दुर्गाचार्यः इत्युच्यते। दुर्गाचार्यः षष्ठशतके आसीत् इति। जम्बूमार्गाश्रमवासी इति सः पुष्पिकायां स्वयमेव लिखति। जम्बूमार्गाश्रमवासी नाम जम्मू इति प्रदेशः अस्मिन् काले विद्यते, कश्मीरप्रान्ते तत्प्रदेशे अयमासीत् इति वदन्ति। तेन निरुक्तशास्त्रोपरि व्याख्यानं विरचितं, यच्च प्रामाणिकं व्याख्यानम् इति पण्डितानां मध्ये गणना अस्ति। तस्य व्याख्यानस्य नाम ऋज्वर्था, ऋज्वर्था इति तस्य व्याख्यानस्य नाम। विस्तृतम् इदं व्याख्यानम्। इदानीं निरुक्तशास्त्रस्य सम्यक् अर्थावगमार्थं ऋज्वर्थाव्याख्यानमेव प्रायः आश्रियते। प्रणेतुर्नाम दुर्गाचार्यः, दुर्गवृत्तिः, दुर्गाचार्यव्याख्यानम् इत्यादि अन्यानि नाम्ना अन्यान्यग्रन्थेषु केवलम् उद्धरणं कुर्वन्ति इति। दुर्गवृत्तौ नाम अस्य व्याख्याने इति, दुर्गाचार्यव्याख्याने इत्यर्थः। दुर्गा इति नाम अस्य नास्ति, दुर्गः इति अस्य नाम। दुर्ग आचार्यः, दुर्गाचार्य षष्ठशतके अयम् आसीत् इति उच्यते। तदनन्तरं स्कन्दमाहेश्वरः इति कश्चित् ऋग्वेदभाष्यं विरचितवान्। अयं स्कन्दस्वामी इत्यपि अन्येन नाम्ना व्यवह्रियते। स्कन्दमाहेश्वरः सः अपि निरुक्तस्य व्याख्यानं विरचितवान्। अन्यदेकं व्याख्यानं लभ्यते निरुक्तनिचयः इति। निरुक्तनिचयः, निरुक्तस्य व्याख्यानं नास्ति एतत्, निरुक्तनिचयः इति ग्रन्थः। एष अस्य ग्रन्थस्य कर्ता वररुचिः। शतं श्लोकाः अस्मिन् ग्रन्थे विद्यन्ते। अयं ग्रन्थः निरुक्तशास्त्राध्ययनार्थम् अत्यन्तम् उपकारी अस्ति। निरुक्तस्यैव साक्षात् व्याख्यानमेतत् नास्ति, निरुक्तशास्त्रग्रन्थमध्ये तदन्तर्भवति। वररुचिकृतः अयं ग्रन्थः। अर्वाचीनकालेपि एवं ग्रन्थाः आगताः सन्ति। यथा अत्र हिन्दीव्याख्याग्रन्थः अस्ति उमाशङ्कर्महोदयस्य, एवं भगवद्दत्तमहाभागेन अर्थः सम्यक् विरचितः अस्ति निरुक्तशास्त्रस्य। अपि च
देवराज यज्वा सह भिन्न देवराज यज्वा तत अहम नेक्स्ट वक्ष्यामि। आधुनिक काले भी केचित् निरुक्त ग्रंथ आगता सन्ति अर्थात व्याख्यात्मक ग्रंथ आगता सन्ति किंतु अन्येषु शास्त्रेषु यावन्तः ग्रंथाः सन्ति तावन्तः ग्रंथाः निरुक्तशास्त्रे न लभ्यन्ते। अत्र कारणमेकमस्ति तदिदानीं प्रकृतं वक्तव्यमस्ति। निरुक्तशास्त्रे अस्मिन्नेव पाठ्यभागे यास्कः कथयति साक्षात्कृत धर्माणः ऋषयो बभूवुः। ऋषयः साक्षात्कृत धर्माणः आसन् धर्मसाक्षात्कारः तेषां स्वयमेव आसीत् इत्यर्थः। अतएव ते दार्शनिकाः दर्शनवन्तः सत्यस्य साक्षात्कारः स्वसामर्थ्येनैव जातः अस्ति। कर्तव्याकर्तव्यविवेकः स्वयमेव प्राप्तः अस्ति। सृष्टिरहस्यं स्वयमेव ज्ञातमस्ति। तादृशाः महर्षयः पूर्वकाले आसन्। ते किं कृतवन्तः? ते असाक्षात्कृतधर्मभ्यः उपदेशेन मन्त्रान् सम्प्रादुः अवरेभ्यः। असाक्षात्कृतधर्मभ्यः उपदेशेन ग्रन्थान् सम्प्रादुः। अवराः नाम ततः अधस्तनाः किञ्चित् मन्दबुद्धयः ये शास्त्रार्थं सम्यक् न जानन्ति सृष्टिरहस्यादिकं नैव जानन्ति ते जनाः तेभ्यः उपदेशमाध्यमेन मन्त्रान् सम्प्रादुः। सम्प्रादुः नाम सम्प्रदायमाध्यमेन प्रदत्तवन्तः इत्यर्थः। अयं साम्प्रदायिकोपदेशः। उपदेशाय ग्लायन्तः अवरे बिल्मग्रहणाय इमं ग्रन्थं समामनासिषुः। किन्तु मन्त्रं प्राप्यापि तस्य अर्थः कः इति अजानन्तः श्रान्ताः शिष्याः इमं ग्रन्थं निरुक्तशास्त्रग्रन्थं समामनासिषुः अभ्यस्तवन्तः। तर्हि अत्र कः अर्थः अस्ति? मन्त्रश्रवणमात्रेण अथवा मन्त्रं विना एव धर्मं ये जानन्ति तेषां कृते यत्किञ्चित् शास्त्राध्ययनम् नावश्यकम्। मन्त्रं ज्ञात्वा अपि यदि धर्माधर्मविवेको न भवति तर्हि शास्त्रस्य साहाय्यम् आवश्यकम्। तर्हि मन्त्रतः धर्मादिज्ञानं नाम तत् कथं भवति? मन्त्राणाम् अर्थज्ञानं भवति चेत् भवति, अन्यथा न भवति। मन्त्राणाम् अर्थज्ञानम् अतीव प्रधानमस्ति। अस्मिन् काले किं जातमस्ति? मन्त्रस्य कः अर्थः इत्यादिकं वयं न जिज्ञासामहे। केवलं कण्ठपाठमात्रेण अस्माकं सामर्थ्यं प्रदर्शितं भवति। वैदिकायां महान् जनः अस्ति, सर्वं कण्ठस्थं कृतवान् अस्ति इत्युच्यते। कण्ठस्थमात्रेण एव सः विद्वान् भवति। अस्मिन् काले, पूर्वकाले तथा नासीत्। अर्थज्ञानम् आवश्यकमासीत्। महाभाष्ये तत्र मन्त्रः उक्तः अस्ति खलु। तत्र निगदेनैव शब्द्यते आगच्छति खलु, यदधीतमविज्ञातम् निगदेनैव शब्द्यते अनग्नाविव शुष्कैधः न तज्ज्वलति कर्हिचित्। अधीतं किन्तु न ज्ञातं, निगदेनैव केवलं कण्ठध्वनिमात्रेण तत् शब्द्यते, तेन फलं न भवति इति स्पष्टतया उक्तवान्। स्थाणुरयं भारहारः किलाभूत् अधीत्य वेदे विदे विद्य वेद वेदं यः न विजानाति योऽर्थम्। अर्थज्ञ इत् ससकसक सकलं भद्रमश्नुते नाकमेति पाप विधूतपाप्मा। स्थाणुरयं भारहारः किलाभूत् श्रुतिमधीत्यापि यः अर्थं न विजानाति सः
भारहारः स्थाणुः इत्युक्तानि भारग्राही स्तम्भः भारमात्रं धारयति अत्र भारे किम् अस्ति इत्यादिकं न जानाति गर्दभादिवदपि भवति गर्दभोपरि भारः स्थाप्यते चेत् भारं धारयति भारं वहति च सः किन्तु तत्र भारे किम् अस्ति इति न जानाति न ज्ञायते तद् व्यर्थं तत्र छान्दोग्ये एकं वाक्यमस्ति खलु यदेव करोति श्रद्धया यदेव करोति श्रद्धया विद्यया उपनिषदा तदेव वीर्यवत्तरं भवति यद्वा कार्यम् अस्माभिः क्रियते तच्च यदि ज्ञानपूर्वकं क्रियते श्रद्धापूर्वकं क्रियते तत् वीर्यवत्तरं भवति इत्युक्तवान् रहस्यज्ञानपूर्वकं क्रियते तद् वीर्यवत्तरं भवति तर्हि अर्थज्ञानपूर्वकं क्रियते चेत् श्रेष्ठम् इति तु प्राचीनकालादस्त्येव अर्थ एव न ज्ञायते चेत् तत् सर्वं व्यर्थं भवति तस्मादत्र मन्त्राणाम् अर्थज्ञानार्थं निरुक्तशास्त्रम् आवश्यकं भवति बिल्मग्रहणाय ग्लायन्तः अवरे इमं ग्रन्थं समाम्नाशिषुः बिल्मग्रहणाय नाम भेदेन विवेकेन ग्रहीतुम् असमर्थाः इमं ग्रन्थम् अभ्यस्तवन्तः इति उक्तवान् निरुक्तशास्त्रस्य उत्पत्तिः एवं जाता आसीत् तर्हि तत्र तैः किं कृतमासीत् इति चेत् निघण्टुः इति निघण्टुः निघण्टुः इति कश्चित् ग्रन्थः अयं प्राचीनकालात् अस्ति निरुक्तशास्त्रादपि प्राचीनकालात् अस्ति निघण्टुः महाभारतस्य उल्लेखः लभ्यते नैघण्टुकपदाख्याने विद्धि मां वृषमुत्तमम् महाभारते सर्वमस्ति नैघण्टुकपदाख्याने वृषो हि भगवान् धर्मः ख्यातो लोकेषु भारत नैघण्टुकपदाख्याने विद्धि मां वृषमुत्तमं कपिः वराहश्रेष्ठश्च धर्मश्च वृष उच्यते तस्मात् वृषाक् कपिं प्राह कश्यपो मां प्रजापतिः इति महाभारते अस्ति वृषाकपिः इति शब्दस्य अर्थम् एवं व्याख्यातवान् सः कश्चित् महर्षिः सः निघण्टुग्रन्थस्य व्याख्यानं कृतवान् इत्युपलभ्यते निघण्टु इत्यस्य कः अर्थः निघण्टुः नाम वैदिकशब्दसङ्ग्रहः वैदिकशब्दानां सङ्ग्रहः कोशः तत्र अर्थः नास्ति उदाहरणम् अहं प्रदर्शयामि अत्र अस्मिन्नेव ग्रन्थे अस्ति यथा गौः गौः ग्मा ज्मा क्ष्मा क्षा क्षोणिः क्षमा क्षोणिः क्षितिः एवं शब्दानुच्चारन् इत्येकविंशतिः पृथिवी नामधेयानि पृथिवी वाचकशब्दानां सङ्ग्रहः एवं सूर्यस्य जलस्य इन्द्रस्य अन्यान्यदेवतानां नामधेयानि एवं सङ्ग्रहितानि सन्ति केचित् शब्दाः इत्थं सङ्ग्रहिताः अनेकार्थकशब्दाः एकत्र स्थापिताः एकस्य शब्दस्य अनेके अर्थाः अस्माकं शब्दकोशे नानार्थकोश भागः इत्यस्य नानार्थवर्गः इत्यागच्छति खलु अमरकोशे तद्वत् एकस्य शब्दस्य अनेके अर्थाः अनेकार्थकशब्दानाम् एकत्र सङ्ग्रहः
अन्य अध्याय सह अन्यस्मिन् अध्याये तद्भवति अन्यस्मिन् अध्याये भिन्नं भवति एकार्थवाचकः अनेके शब्दाः अनेकार्थवाचकः शब्दाः एवम् अन्यान्यरीत्या अत्र संग्रहः कृतः अस्ति कति शब्दाः इति चेत् सप्त षष्ठि उत्तर एकशताधिक एकसहस्रं शब्दाः आहत्य अत्र सन्ति निघण्टुः इति ग्रन्थभागः सः निघण्टुः इति ग्रन्थभागः निरुक्तशास्त्रस्य अयम् एकः भागः एव अनिवार्यः अयं भागः यथा युष्माकं कौमुदीग्रन्थे सिद्धान्तकौमुदीग्रन्थे आदौ ग्रन्थस्य प्रारम्भे एव माहेश्वरसूत्राणि इति प्रदत्तं ग्रन्थस्य सः भागः भागत्वेन गृहीतः तद्वत् एवं शब्दाः स्थापिताः सन्ति ते च वैदिकशब्दाः न लौकिकाः लोकेऽपि दृश्येरन् किन्तु वेदमन्त्र अर्थावगमनतात्पर्येण तत्र सङ्गृहीताः सन्ति अनादिकालात् प्रवृत्तः सः ग्रन्थः यास्कादपि प्राक् तैव उक्तं महाभारतोल्लेखः प्रदर्शितः नैघण्टुकपदाख्याने विद्धि मां वृषमुत्तमं यास्कः किं कृतवान् अस्य एव अर्थं निरूपितवान् यत् अर्थनिरूपणभागः यः यः अस्ति इतः परम् अध्याय अध्याय इत्यागच्छति तस्य निरुक्तम् इति नाम अस्य ग्रन्थस्य स्वरूपमेवमस्ति नेक्स्ट् अध्याय एवम् आगच्छति तत्रापि काचित् व्यवस्था अस्ति तत् तस्मात् गवादिदेवपत्न्यन्तः भागः निघण्टुः इत्युच्यते गोशब्दादारभ्य देवपत्न्यः देवपत्न्यः इति द्विरुच्चारः अन्ते कृतः तेन ग्रन्थसमाप्तिः दृश्यते देवपत्न्यः इति शब्दः अन्ते गवादि देवपत्न्यन्तः भागः निरुक्त ग्रन्थत्वेन तत्र अस्ति न निघण्टु ग्रन्थत्वेन दृश्यते गोशब्दादारभ्य अत्र अन्ते देवपत्न्यः इति शब्दः देवपत्नी इत्यपि न देवपत्न्यः इति प्रदत्तम् एते ये शब्दाः सन्ति एते शब्दाः कठिनशब्दाः सन्ति अपि च तेषाम् अर्थावगमनेन प्रायः मन्त्रेषु अन्यत्र अन्यत्रापि सम्यक् अर्थबोधः सिद्ध्यति तदर्थं तादृशाः शब्दाः अत्र गृहीताः अस्यैव व्याख्यानं यास्कः कृतवान् अस्ति निघण्टु इति शब्दस्य कः अर्थः इत्यादिकं सामग्रेण प्रदर्शयति यास्कः एवं प्रवृत्तस्य अस्य निरुक्तशास्त्रस्य फलं किम् इति चेत् यास्केनैव तदुक्तं व्याकरणस्य कारत्स्न्यं स्वार्थसाधकञ्च इति व्याकरणस्य कारत्स्न्यम् इति वदति व्याकरणस्य कारत्स्न्यं नाम कः अर्थः इति चेत् व्याकरणस्य परिपूर्णता व्याकरणशास्त्रे किम् अस्ति शब्दरूपसिद्धिः दृश्यते प्रधानतया तत्र अर्थज्ञानापेक्षया शब्दरूपसिद्धिः प्रधानतया क्रियते मुख्यतया क्रियते किन्तु तस्य इदानीम् अर्थभागः यः अस्ति तत्सिद्धिरपि भवति चेत् कार्त्स्न्यं सम्पूर्णता भवति कृत्स्नत्वं साकल्यं सिद्ध्यति तस्मात् व्याकरणस्य कार्त्स्न्यमपि अत्र अस्य अस्ति इति एष एव ग्रन्थकारः अग्रे दर्शयिष्यति अपि च अत्र निरुक्तं नाम व्याकरणशास्त्रस्य सोदरशास्त्रं भ्रातृशास्त्रम् इत्यपि वक्तुं शक्यते अस्माभिः यतोहि अत्र निरुक्तिः या या प्रदर्श्यते तत्र धातुः परिकल्प्यते धातुः प्रत्यय इत्यादीनां परिकल्पना अस्ति किन्तु तत् कथञ्चिदप्यस्ति व्याकरणरीत्या एव स्यादिति नास्ति
निरुक्तकारस्य दृष्ट्या किम् अस्ति निरुक्तकारस्य दृष्ट्या सर्वमेव पदं धातुजन्यं भवति अपि च वैयाकरणानां मतं यदस्ति वाक्ये क्रिया एव प्रधाना भवति इति तस्मात् तिङन्तमुख्य विशेषकशाब्दबोधः इति यः स्वीक्रियते तस्य वस्तुतः प्राचीन उल्लेखः निरुक्तशास्त्रे लभ्यते निरुक्तशास्त्रे एव तदस्ति भावप्रधानमाख्यातं निरुक्तस्य वाक्यं तत् सत्त्वप्रधानानि नामानि तद्यत्र उभे भावप्रधाने भवतः निरुक्तस्यैव वाक्यमेतत् यत्र नामपद पदं क्रियापद पद पदञ्च भवति तत्र क्रिया एव प्रधाना भवति द्रव्यवाचकशब्दः यः अस्ति तत्र द्रव्यमेव प्रधानं भवति भावप्रधानमाख्यातं भाव नाम क्रिया क्रियाप्रधानमाख्यातं भवति तर्हि तद्यत्र उभे यत्र द्वयमपि तिष्ठति अर्थात् वाक्यम् इत्यर्थः वाक्ये द्वयमपि भवति खलु नामपदमपि भवति क्रियापदमपि भवति तत्र कस्य प्राधान्यम् इति प्रश्ने सति तत्र भावस्यैव प्राधान्यम् इति यास्कः यास्कस्य प्राचीन उल्लेखः तत्र लभ्यते अनेकानि वाक्यानि निरुक्तस्थानि वाक्यानि अनेकानि बहुत्र उद्ध्रियन्ते यथा महाभाष्ये गौरश्वः पुरुषो हस्ति गौरश्वः पुरुषो हस्ति इति वाक्यं निरुक्ते अस्ति एवं नायं स्थाणोरपरपराधो यदेन मन्धो न पश्यति एतत् बहुत्र उल्लिख्यते तत् निरुक्तस्थं वाक्यं निरुक्तशास्त्रं नाम अतीव प्रामाणिकं शास्त्रं तत् नायं स्थाणोरपराधः यदेन मन्धो न पश्यति प्रसिद्धमस्ति खलु इदं वाक्यम् अतः निरुक्तस्य अपलापः केनचिदपि न कृतः कर्तुं न शक्यते अस्य कथं समन्वयः स्यात् इत्यत्र भवद्भिः सायणभाष्यम् अवलोकयितुं शक्यं सायणस्य यत् दीर्घं भाष्यं भवति वेदे तद् भाष्यम् अवलोक्यते चेत् निरुक्त उल्लेखपूर्वकमेव सः मध्ये मध्ये अर्थान् प्रदर्शयति निरुक्तस्य सहायं विना अर्थग्रहणं न भवति तात् अत्र कस्य शब्दस्य कः अर्थः इति तु संशयो जायते तदा अस्य के के अर्थाः सन्ति इति ज्ञातुम् एकैकः कोशः नाम निरुक्तम् निघण्टोः व्याख्यानं यत् निरुक्तशास्त्रमिति यत् यास्कप्रणीतं कृतं तद्वत् देवराजयज्वा इति कश्चित् प्राचीनः पण्डितः किं कृतवान् निघण्टु निर्वचनम् इति ग्रन्थं यास्कवदेव विरचितवान् किन्तु तथा दीर्घः ग्रन्थः सः नास्ति किञ्चित् संक्षिप्तः ग्रन्थः देवराजयज्वा किन्तु प्रामाणिकतया स्वीकृतमस्ति यास्कस्यैव निरुक्तम् वेदमन्त्रपूर्वकमेव सर्वं प्रवृत्तम् इत्युच्यते अस्माकं मनुस्मृतौ तथा वाक्यमेव अस्ति आरम्भे सर्वेषां सतु नामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे वेदशब्दतः एव सर्वं निर्मितवान् अर्थात् सृष्टेः यः आरम्भः इत्युच्यते आरम्भः सृष्टेः आरम्भे वेदज्ञानं स्वीकृत्य एव इमां सृष्टिं विरचितवान् परवर्तिनीं सृष्टिं कृतवान् तर्हि सृष्टेः रहस्यज्ञानम् अत्रैव निहितमासीत् इत्यर्थः तत् ज्ञानम् अवलम्ब्य ब्रह्मा कृतवान्
भागवते अस्य वर्णना अस्ति प्रचोदितायेन पुरा सरस्वती विदरूपवाक् विष्णुना प्रचोदिता ताम श्रुत्वा ताम ज्ञात्वा ब्रह्म सृष्टिं प्रवर्तितवान् इति अर्थात ज्ञानस्य संग्रह ज्ञानस्य पिण्डः एव वेदः तत् पिण्डम् अन्तः चित्ते संस्थाप्य ब्रह्म सृष्टिं प्रवर्तितवान् तस्मात् सर्वमेव ज्ञानम् यदस्ति तत् वैदिकमस्ति वस्तुतः लौकिकं सामान्यमपि ज्ञानं तत् अपौरुषेयमेव भवति लोके यत् ज्ञानमस्ति खलु अस्माकं जीवनार्थम् यत् ज्ञानमस्ति लोके उदाहरणं दधिनिर्माणं गोदोहनं कर्तव्यं शुनकस्य न कर्तव्यं गोदोहनमेव कर्तव्यं तत् कृत्वा आतञ्चनं पुनः तस्य क्वथनं कर्तव्यं क्वथनादनन्तरं शीतलीकर्तव्यं शीतलीकरणानन्तरम् आतञ्चनं दध्नासाकं मिश्रणम् आतञ्चनानन्तरं श्वः प्रातः वा अथवा दीर्घकालादनन्तरं वा दधि भवति एतत् ज्ञानं यदस्ति एतत् ज्ञानं केनचित् निर्मितं न भवति अतः लोके ज्ञानस्य सृष्टिर्नास्ति ज्ञानस्य निर्माणं नास्ति ज्ञानस्य अन्वेषणम् अथवा ज्ञानस्य ग्रहणम् इति तु अस्ति ग्रहणमस्ति नाम आलरेडि तदस्ति पदार्थादीनां निर्माणम् अस्ति ज्ञानस्य निर्माणं नास्ति तेनैव ज्ञायते एतत् सर्वमेव ज्ञानं पुरुषनिर्मितं नास्ति अपौरुषेयमेव तत् अद्वैतादिदृष्ट्या तु साङ्ख्यादिदृष्ट्या तु सर्वम् अपौरुषेयं स्यात् साङ्ख्यदृष्ट्यापि तथैव सर्वमेव यथा भाषणं श्रवणम् आलोचनं सर्वमेव पुरुषस्य नास्ति खलु पुरुषस्य नास्ति तत् एवं प्रकृतिकार्यम् इत्युच्यते तत् सर्वं पुरुषस्य कार्यं नास्ति तत् गुणा गुणेषु वर्तन्ते अपौरुषेयं तदालोचनम् एवं गाम्भीर्येणापि प्रवर्तते किन्तु लोके किं भवति व्यावहारिकं ज्ञानं यदस्ति तत् अत्यन्तं परिचयात् लौकिकमिव प्रतिभाति अस्माकं किन्तु सृष्टेः आरम्भम् अवलोकयामश्चेत् पश्यतु सर्वमेव सृष्टिरहस्यं वेदे निहितमासीत् तदनुसृत्यैव ब्रह्म सृष्टिं निर्मितवान् तर्हि किं जातं लौकिकम् अपि ज्ञानं तत्र आसीत् इत्यर्थः किन्तु परिचयकारणात् वयं किं कुर्मः लौकिकं पारमार्थिकम् इति तत्र भेदं परिकल्पयामः एवं ज्ञानसागरभूतः वेदः यः अस्ति तस्य मन्त्राणाम् अवगमनार्थं निरुक्तशास्त्रमागतम् इति तु अत्र दृश्यते एतत् अस्माकं अधिकैः वर्गैः कर्तुं न शक्यते सूक्तवर्गः अपि अस्ति खलु तत्र सायणभाष्योपेतानि कानिचन सूक्तान्यपि भवन्ति तस्मात् प्रायः पञ्चविंशतिः षड्विंशतिर्वा सप्तविंशतिर्वा वर्गाः अस्माकं भवन्ति तावता एव एतत् सर्वं समापनीयम् अपि अस्ति अतः अग्रिमवर्गतारभ्य वयं ग्रन्थस्य साक्षात् प्रवेशं कुर्मः अस्तु तर्हि